सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन राजा सर्वदा प्रजाहितमेव चिन्तयति स्म सः। मम प्रजानां जीवनं समृद्धं भवेत्, प्रजाः जीवने आनन्देन तिष्ठेयुः इति चिन्तनं तस्य। तदर्थं बहुधा प्रयासं करोति स्म सः। कदाचित् सः रथे उपविश्य अरण्यमार्गेण गच्छन् आसीत्। तदवसरे तेन सुमधुरः वेणुनादः श्रुतः। आश्चर्यम् अनुभवन् सः रथात् अवतीर्य वेणुनादम् अनुसृत्य अगच्छत्। अनतिदूरे एव कश्चन अजपालकः वृक्षस्य अधः उपविश्य वेणुवादने मग्नः आसीत्। अनतिदूरे अजाः तृणचरणे मग्नाः आसन्। राजा तम् उपसर्प्य तस्य पार्श्वे अतिष्ठत्। वेणुवादने नितरां मग्नः अजपालकः तु राज्ञः आगमनम् अपि न ज्ञातवान्। किञ्चित् कालानन्तरं सः वेणुवादनं स्थगितवान्। तदा राजा अपृच्छत्, भोः, साम्राज्यमेव प्राप्तवान् इव महती आनन्दे मग्नः भवान् वेणुवादनं करोति स्म। कथम् एषा सन्तोषस्थितिः प्राप्यते भवता इति। साम्राज्यप्राप्त्या महान् आनन्दः प्राप्यते इति कः भवन्तम् अवदत्? वस्तुतः वेणुवादनस्य साम्राज्यप्राप्तेः च न सादृश्यम्। साम्राज्यप्राप्त्या किं महान् आनन्दः न प्राप्येत? राजा आश्चर्येण अपृच्छत्। न सर्वथा साम्राज्यं भोगसुखाय भवेत्, किन्तु साम्राज्यप्राप्त्या मानवः सेवकः इव भवति, भोगस्य दासः इव भवति सः। सेवकस्य दासस्य वा स्वातन्त्र्यं कथं स्यात्? स्वातन्त्र्याभावे आनन्दः च कथम्? भवान् तु अजान् पालयन् दारिद्र्येण जीवनं यापयति। एवं स्थिते भवतः स्वातन्त्र्यं क्व? आनन्दश्च कथं प्राप्येत इति अपृच्छत् राजा। अहं तु भगवच्चिन्तनं कुर्वन् सर्वचिन्ताभ्यः मुक्तः सन् मनोवाक्कायकर्मसु स्वतन्त्रः। वेणुवादने एव मम लीनता। तदवसरे कापि चिन्ता मां न बाधते। एवं धनस्य, स्वातन्त्र्यस्य, आनन्दस्य च न कोऽपि सम्बन्धः इति विवृतवान् सः अजपालकः। तस्य चिन्तनस्य श्रेष्ठताम् अवगच्छन् राजा भवान् अस्ति महात्मा इति वदन् तं नमस्कृतवान्।